नमो तस्से भगवतो अरहतो सम्मा सम्बुद्धस्से नमो तस्से भगवतो अरहतो सम्मा सम्बुद्धस्से नमो तस्से भगवतो अरहतो सम्मा सम्बुद्धस्से इति पिसो भगवा अरहं सम्मा सम्बुद्धो विद्याचरण सम्पन्नो सुगतो विदुवानुत्तरो पुरुष धम्मसारथि सत्था देव मनुष्याणां बुद्धो भगवाति स्वाक्षातो भगवता धम्मो संदेट्टिको अकालिको एपस्सिको ओपनैको पश्चात्तं वेदि सब्बो इत्येषु पटिपन्नो भगवतो सावक संघो उजु पटिपन्नो भगवतो सावक संघो न्याय पटिपन्नो भगवतो सावक संघो सामीचि पटिपन्नो भगवतो सावक संघो यदिदं चत्वारि पुरेश योगानि अष्ट पुरेश पुग्गलायेश भगवतो सावक संघो आहुनेयो पाहुनेयो दक्षिणेयो अंजलि करणीयो अनुत्तरं पुण्यक्षेत्रं लोकस्याति तेन सत्यवाज्येन पातु तं रत्नत्रयम् एतेन सत्यवाज्येन पातु तं रत्नत्रयम् एतेन सत्यवाज्येन पातु तं रत्नत्रयम् बाहुं सहस्रमभिनिर्मित सायुधं तं गिरिमेखलां उदित घोरससेन मारं दानादिधम्म विधिना जित्वा मुनिन्दो तं तेजसा भवतु तेजाय मङ्गलानि मारातिरेकमभियुञ्जित सब्रतिं घोरं पनारकमकमदद्दयखं खं चे सुदन्तविधिना जित्वा मुनिन्दो तं तेजसा भवतु तेजाय मङ्गलानि नालागिरिं गजवरं अतिमध्यभूतं धावग्गिचक्रमसनीव सुदारुणं तं मित्तं बुषेकविधिना जित्वा मुनिन्दो तं तेजसा भवतु तेजाय मङ्गलानि उक्खेत खड्गमतिहत सुदारुणं तं धावन्ति योजन पतङ्गुलिमालवं तं युद्धेभे सङ्खत मनोजित्वा मुनिन्दो तं तेजसा भवतु तेजाय मङ्गलानि गत्वा काष्ठमुदरं इव गभ्यिनीयाचिन्ताय दोट्टवचनं जनकाय मध्ये संदेन सोमविधिना जित्वा मुनिन्दो तं तेजसा भवतु तेजाय मङ्गलानि सच्चं विहाय मति सच्चकवादकेतुं वादाभिरोपितमनं अत्यन्तभूतं पञ्जापदीपजलितो जित्वा मुनिन्दो
तं तेजसा भवतु ते जय मङ्गलानि नन्दोपनन्द भुजगं विबुधं मैत्रीं बुद्धेन तेन भुजगेन नमापयन्तो युद्धोपदेशविधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जय मङ्गलानि योगादित्यभुजगेन सुदाष्टर्थं ब्रह्मं विशुद्धे ज्योतिमिद्धिपकाभिधानं ज्ञानागधेन विधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जय मङ्गलानि तापि बुद्ध जय मङ्गल अष्टगाथायो वाचको दिन दिने सरते मतं दीत्वाननेकविधानि चोपद्यवानि मुखं सुखं अधिगमेय नरो सपञ्जो एवं विसुतं एकं समयं भगवा सवत्यं विहरति चेद्वने अनाथपिण्डिकस्य आरामे अथ को अन्यतरा देवता भिक्खं दायरात्या भिक्खं त्वन्ना केवलकप्पं जेतवनं भासित्वा येन भगवातेनुपसङ्कमित्वा भगवन्तं अभिवादित्वा एकमन्तं अट्ठासी एकमन्तं ठिताकोसा देवता भगवन्तं गाथाय अज्यभासे बहुदेवा मनुष्या च मङ्गलानि अचिन्तयं आकाङ्क्षमाना उत्थानं ब्रूहि मङ्गलमुत्तमं असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानां एतं मङ्गलमुत्तमं पतिरूपदेशवासो च बुभ्भे च कथपुण्यता आत्मसंमापनिधि च एतं मङ्गलमुत्तमं बाहुराज्ञां च शिप्पां च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमं माता पितुपट्टानं बुद्धदारस्य सङ्गो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमं दानं च धम्मचर्या च ज्ञातकानं च सङ्गो अनवज्यानि कर्माणि एतं मङ्गलमुत्तमं आरति विरति पापमज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमं गारवो च निवासो च सन्तुष्टे च कथं युता कालेन धम्मश्रवणं एतं मङ्गलमुत्तमं खं तेजसो वचस्सता समनानं च दर्शनं कालेन धम्मसाकच्छा एतं मङ्गलमुत्तमं तपो च ब्रह्मचर्या च आर्यसत्यानदर्शनं निब्बाणसाक्ष्यक्रिया च एतं मङ्गलमुत्तमं पुष्टस्य लोकधर्मे चित्तं यासनकम्पति पुनरेतेन सत्यवाक्येन सोत्थिते होतु सर्वदा एते
ඒතේන සච්ච වජ්ජේන සොත්තිතේ හෝතු සබ්බදා ඒතේන සච්ච වජ්ජේන සොත්තිතේ හෝතු සබ්බදා එවං මේ සුතං ඒකං සමයං භගවා සාත්‍යං විහෙරති ජේතවනේ අනාථ පින්ඩිකස්ස ආරාමේ තත්‍ර කෝ භගවා භික්ඛෝ මන්තේති භික්ඛෝ දෙපදං තේති තේ භික්ඛෝ භගවතෝ පච්චස්සෝ සුං භගවා ඒතදවෝචේ භූත පුබ්බං භික්ඛවේ දේවාසුර සංගාමෝ සමුපබ්බුලෝ අහෝති අතකෝ භික්ඛවේ රක්ඛෝ දේවානමින්දෝ දේවේ තාවතින් සච්මන්තේ දේරාචේ මාරිසා දේවානං සංගාමගතානං උපජ්ජේය භයං වා චම්පිතත්තං වා රෝමහංසෝ මමේව තස්මින් සමයේ දයග්ගං උල්ලෝකේයාත මමං නිවෝ දයග්ගං උල්ලෝකයතං යං භවිස්සති භයං වා චම්පිතත්තං වා රෝමහංසෝ වා සෝපයිස්සති නෝචේ මේ දයග්ගං උල්ලෝකේයාත අත පජාපදෙස්ස දේවරාජස්ස දයග්ගං උල්ලෝකේයාත පජාපදෙස්ස හිවෝ දේවරාජස්ස දයග්ගං උල්ලෝකයතං යං භවිස්සති භයං වා චම්පිතත්තං වා රෝමහංසෝ ආසෝ පයේස්සති නෝචේ පජාපදෙස්ස දේවරාජස්ස දයග්ගං උල්ලෝකේයාත අත වරුණස්ස දේවරාජස්ස දයග්ගං උල්ලෝකේයාත වරුණස්ස ඒවෝ දේවරාජස්ස දයග්ගං උල්ලෝකයතං යං භවිස්සති භයං වා චම්පිතත්තං වා ලෝමහංසෝ වාසෝ පයේස්සති නෝචේ වරුණස්ස දේවරාජස්ස දයග්ගං උල්ලෝකේයාත අත ඊසානස්ස දේවරාජස්ස දයග්ගං උල්ලෝකේයාත ඊසානස්ස ඉවෝ දේවරාජස්ස දයග්ගං උල්ලෝකයතං යං භවිස්සති භයං වා චම්පිතත්තං වා ලෝමහංසෝ වාසෝ පයේස්සති තං කෝපන භික්ඛවේ අක්ඛස්සවා දේවානමින්දස්ස දයග්ගං උල්ලෝකයතං පජාපදෙස්සවා දේවරාජස්ස දයග්ගං උල්ලෝකයතං වරුණස්සවා දේවරාජස්ස දයග්ගං උල්ලෝකයතං ඊසානස්සවා දේවරාජස්ස දයග්ගං උල්ලෝකයතං යං භවිස්සති භයං වා චම්පිතත්තං වා ලෝමහංසෝ ආසෝ පයේතාපිනෝපි පයේත තං කිස්ස හේතු සක්කෝ භික්ඛවේ දේවානමින්දෝ අවිතරාගෝ අවිත දෝසෝ අවිත මෝහෝ භේරොච්ඡං භේඋත්‍රාසි පලායිති අහං චකෝ භික්ඛවේ වං වදාමි සචේතුම්මාකං භික්ඛවේ අරඤ්ඤගතානං වා රුක්ඛමූලගතානං වා ශුඤ්ඤාගාරගතානං වා uppajjeyya භයං වා චම්පිතත්තං වා ලෝමහංසෝ වා මමේව තස්මින් සමයේ අනුස්සරේයත ඉතිපිසෝ භගවා අරහං සම්මා සම්බුද්ධෝ විජ්ජාචරණ සම්පන්නෝ සුගතෝ ලෝකවිදෝ අනුස්සරේයත
අනුත්තරෝ පුරිස ධම්මසාරති සත්තා දේව මනුස්සානං බුද්ධෝ භගවාදේ මමං හිවෝ භික්ඛවේ අනුස්සරතං යං භවිස්සති භයං වා චම්බිතත්තං වා ලෝභං සෝවාසෝ පයේස්සති නෝචේ මං අනුස්සරේයාත අත ධම්මං අනුස්සරේයාත ස්වාක්ඛාතෝ භගවතා ධම්මෝ සංදිට්ඨිකෝ අකාලිකෝ ඒපස්සිකෝ ඕපනයිකෝ පච්චත්තං වේදිතබ්බෝ විඤ්ඤෝ හේතේ ධම්මං යෝ භික්ඛවේ අනුස්සරතං යං භවිස්සති භයං වා චම්බිතත්තං වා ලෝභං සෝවාසෝ පයේස්සති නෝචේ ධම්මං අනුස්සරේයාත සංඝං අනුස්සරේයාත සුපටිපන්නෝ භගවතෝ ශාවක සංඝෝ උජුපටිපන්නෝ භගවතෝ ශාවක සංඝෝ ඥායපටිපන්නෝ භගවතෝ ශාවක සංඝෝ සාමීචි පටිපන්නෝ භගවතෝ ශාවක සංඝෝ යදිදං ජත්තාරේ පුරිස යෝගානි අට්ඨ පුරිස පුද්ගලා ඒස භගවතෝ ශාවක සංඝෝ ආවුනේයෝ පාවුනේයෝ දක්ඛිනේයෝ අංජලි කරණීයෝ අනුත්තරං පුඤ්ඤක්ඛෙත්තං ලෝකස්සාදේ සංඝං යෝ භික්ඛවේ අනුස්සරතං යං භවිස්සති භයං වා චම්බිතත්තං වා ලෝභං සෝවාසෝ පයේස්සති සංකිස්සේතෝ තථාගතෝ භික්ඛවේ අරහං සම්මා සම්බුද්ධෝ විතරාගෝ විතදෝසෝ විතමෝහෝ අභිනුවච්ඡම්බි අනුත්‍රාදි අපලායේතේ ධම්මවෝච භගවායිනං වත්තා සුගතෝ අතා පරං ඒකදවෝච සත්තා අරඤ්ඤේ රුක්ඛමූලේ වා ශුඤ්ඤාගාරේව භික්ඛවෝ අනුස්සරේත සම්බුද්ධං භයං දුම්මාකනෝති යානෝචේ බුද්ධං සරේයාත ලෝකජෙට්ඨං නරාධබං අත ධම්මං සරේයාත නියානිකං සුදේවිතං නෝචේ ධම්මං සරේයාත නියානිකං සුදේවිතං අත සංඝං සරේයාත පුඤ්ඤක්ඛෙත්තං අනුත්තරං එවං බුද්ධං සරං දානං ධම්මං සංඝං ච භික්ඛවෝ භයං වා චම්බිතත්තං වා ලෝභං සෝනහෙස්සති යයාසනගතා විරාජෙත්වා මාරං සවායිනින් චතුසච්ඡාමතර සංඝේ පිවෙන්සු නරාත භාතන්නං කරාදයෝ බුද්ධාට්ඨී සතිනායකා සබ්බේ පතිට්ඨිතා තුයං මත්තකේ මුනිසරා සිරේ පතිට්ඨිතා බුද්ධා ධම්මෝ ච තව රෝචනේ සංඝෝ පතිට්ඨිතෝ තුයං මුරේ රබ්බ ගුණාකරෝ හදේ අනුරුද්ධෝ ච සාරිපුත්තෝ ච දක්ඛිනේ කුණ්ඩඤ්ඤෝ පිට්ඨිවාගස්මින් මොග්ගල්ලානෝ සිවාමකේ දක්ඛිනේ සවනේ තුයං ආහුං ආනන්ද රාහුලා කස්සපෝ ච මහානාමෝ උභෝසං වාම සෝතකේ සංදේ පිට්ඨිවාගස්මින් සෝයෝ වියපමංකරෝ නිසින්නෝ සිරි සංපන්නෝ සෝභිතෝ මුනි පුංගවෝ කුමාර කස්සපෝ නාමේ මයේසි චිත්‍රවාදකෝ සෝතෝයං වදනේ නිච්ඡං
पतिष्ठसि गुणकरो पुण्यो अङ्गुलिमालो च उपालिनं दधीमहि थेरा पञ्चमे जाता ललाटे तिलका तव शेषासीति महाथेरा विजिता जिन सावका जलं दासील तेजेन अङ्गमङ्गे सुसंठिता रत्नं पुरतो आसीदक्षिणे मित्रसुत्रकं ध्वजगं पच्यतो आसीवामे अङ्गुलिमालकं कन्दमूलपरितं च आटनाट्यसूत्रकं आकालच्छदनं आशीषेधापाकारसंहिता जिनानाबलसंयुक्ते धम्मपाकारलङ्कते वसतो ते चतुर्विज्जेन सदालं बुद्धपञ्जरे वातपित्तादिसंजाता बाह्यज्जत्पद्मवासेसा विलयं यन्तो अनन्तगुणतेजसाजिन पञ्जरमज्जट्ठं विरलं तं महीतले सदा पालयन्तु त्वं सभ्ये ते महापुरुषा सभाइच्छेदमज्जन्तगतो दुरत्थो जिनानुभावेन जितोपपद्मो बुद्धानुभावेन अतारिसङ्घो चरासि सद्धम्मनुभाव पालितो इच्छेदमज्जन्तगतो दुरत्थो जिनानुभावेन जितोपपद्मो धम्मानुभावेन अतारिसङ्घो चरासि सद्धम्मनुभाव पालितो इच्छेदमज्जन्तगतो दुरत्थो जिनानुभावेन जितोपपद्मो संघानुभावेन अतारिसङ्घो चरासि सद्धम्मनुभाव पालितो सद्धम्मपाकार परीक्षितो से अट्टारियाट्टदिशासु हन्ति इत्थन्तरे अट्ठनाथा भवन्ते युद्धं वितानं वजिनाठिता ते भिन्दन्तो मारथेनं तव धीरचिठितो बोधिमारुह्य दत्ता मुग्गल्लानो शिवामे वसति भुजतटे दक्षिणे सारिपुत्रो धम्मो मध्ये उरग्निं विरति भवतो मुग्गतो मोरयोनिं सम्पत्तो बोधिसत्तो चरणयुगगतो भानुलोकेकनाथो सब्भावमङ्गलमुपद्रवदुर्निमित्तं सभ्येति रोगगादोषमशेषनिन्दा सब्बान्तराय भयदोषुपिनं अकन्तं बुद्धानुभावपवरेण पयातु नाथं सब्भावमङ्गलमुपद्रवदुर्निमित्तं सभ्येति रोगगादोषमशेषनिन्दा सब्बान्तराय भयदोषुपिनं अकन्तं सङ्घानुभावपवरेण पयातु नाथं तन्नाङ्करो महावीरो मेधाङ्करो महायशो शरणङ्करो लोकहितो दीपाङ्करो युतीन्द्रो पुण्यज्ञो जनपामुखो मङ्गलो पुरुषासमो सुमनो सुमनो धीरो रेवतो रतिवदनो शोभितो गुणसम्पन्नो अनोमदास्यमुत्तमो पदुमो लोकपाज्योतो नारदो वरसारथि पदमुत्तरो सत्सारो सुमेधो अग्रपुग्गलो सुजातो सब्बलोकगोप्यदास्ये नराधभो अर्थदास्ये कारुणिको धम्मदास्ये तमोनुदो सिद्धातो असमो लोके
दिस्सो वरद संवरो पुत्सो वरद संबुद्धो विपासी च अनुपमोदिके रब्बहितो दत्ताविस्सभो सुखदायको ककुसन्धो दत्तवाहो गोणागमनो रणञ्जो कत्पोजिहं पन्नो गोतमो सक्यपुङ्गवो ते संसच्चेन शीलेन कान्तिमित्तफलेन च देपितं अनुरक्षन्तु आरोग्येन सुखेन च ते संसच्चेन शीलेन कान्तिमित्तफलेन च देपितं अनुरक्षन्तु आरोग्येन सुखेन च सच्चेन शीलेन कान्तिमित्तफलेन च देपितं अनुरक्षन्तु आरोग्येन सुखेन च त्वा पारमी सब्बे सब्बे पज्ये गणायका शिवले गुणतेजेन परित्रं तं भनामहेन जालिति जालिता वियायि उवामयि स्वाहा बुद्धसामि बुद्धसत्यां नासासि मे च मोदितं आनजालीति सञ्जलिं सदैव मनुष्यपूजितं सब्बलाभा भवन्तु ते शिवली च महाथेरोऽसो रहो पच्चयादिनं प्रियो देव मनुष्याणां प्रियो ब्रह्माणमुत्तमो प्रियो नागसुपन्नानां वीरीन्द्रियं नमामहं पदुमुत्तरो नाम जिनो सब्बधम्मेषु चक्कुमायितो दत्तदास्तं कप्पे उपज्जिनायको धात्ताहं द्वारमूलोऽहं महादुःखसमर्पितो माता मे चन्ददानेन एव मातसु दुःखिता खेदे दुःखिज्यमानेषु अर्हद्रमपापुनि देवानागामनुष्या च पच्चयानुपनिन्ति मे पदुमुत्तरनामं च विपस्यं च विनायकं तं पूजयं पमुदितो पच्चये हि विशेषतो ततो हेदं विशेषेण कामानं विपुलोत्तमं लाभं लभामि लभ्यत् वने गामे जले तले तदा देवोपनीते ममद्धाय महामति वाच्यये महावीरो ससङ्गो लोकनायको पठितो मया बुद्धो गन्त्वारेव मद्दस ततो जेतवनं गन्त्वा एतदग्रे तपेतिमं रेवतं दर्शनत्ताय यदा याति विनायको किंसभिक्खुदात्से सालोकग्नायको लाभीनं शिवलीयग्गो मम दिशेषु भिक्खवो सब्बलोकैतो दत्ता गित्तये परिराधुमं किलेदाजाभितामह्यं भवागभ्ये समूहता नागो बन्धनं छित्त्वा विहरामि अनाथवो स्वागतं वद मे आदे बुद्धदिष्टस्सङ्गिकं शिष्यो विद्या अनुपत्ता कथं बुद्धस्य शासनं पठितं विराजतसोदरिमुखानि च अट्टमो जलविन्यासज्जिगता कथं बुद्धस्य शासनं बुद्धपुत्रो महाथेरो शिवलेजिन साधको उग्रतेजो महावीरो तेजसाजिन साधनं रक्षन्तु शीलतेजेन धनवन्तो यशस्विनो एवं तेजानुभावेन सदा रक्षतु शिवलेखपट्टाय
ईति बुद्धस्य बोधिमूले निशीर्य मारसेन पमद्दन्तो सदा रक्षतु जीवने ददपारमितं पत्तु पब्बये जिन साधने गौतम सख्यपुत्रो ये धैर्येण मम जीवने महासावका अशीतिंसो पुण्यधैर्यो यशस्तिनो भवभोगकलाभिषु उत्तमोदेन जीवने एवं अचिन्त्या बुद्धा बुद्धधम्मा चिन्त्या चिन्त्येतु पदं विपाकोति अचिन्त्यो तेषां सच्चेन शीलेन कान्तिमित्तफलेन च वेपितं अनुरक्षन्तु लब्धदुःखविनाशनं तेषां सच्चेन शीलेन कान्तिमित्तफलेन च वेपितं अनुरक्षन्तु लब्धभयविनाशनं तेषां सच्चेन शीलेन कान्तिमित्तफलेन च वेपितं अनुरक्षन्तु सर्वरोगविनाशनं महाकारुणिको नाथो हिताय सर्वपाणिनं पूरयित्वा पारमी लब्ध्वा बोधिमुत्तमं एतेन सत्यवाक्येन होतु ते जयमङ्गलं महाकारुणिको नाथो हिताय सर्वपाणिनं पूरयित्वा पारमी लब्ध्वा बोधिमुत्तमं एतेन सत्यवाक्येन होतु ते जयमङ्गलं महाकारुणिको नाथो हिताय सर्वपाणिनं पूरयित्वा पारमी लब्ध्वा बोधिमुत्तमं एतेन सत्यवाक्येन होतु ते जयमङ्गलं जयन्तो बोधियामूले सज्ञानं नन्दिवर्धनो एवं तुह्यं जयो होतु जयस्सु जयमङ्गलं जयन्तो बोधियामूले सज्ञानं नन्दिवर्धनो एवं तुह्यं जयो होतु जयस्सु जयमङ्गलं जयन्तो बोधियामूले सज्ञानं नन्दिवर्धनो एवं तुह्यं जयो होतु जयस्सु जयमङ्गलं सत्त्वा बुद्धरत्नं औषधम् उत्तमं वरं हितं देवमनुस्वारं बुद्धतेजेन सोत्तिनानस्सन्तु बद्धवा सभ्ये दुःखावोपगमिन्तु ते सक्त्वा धम्मरत्नं औषधम् उत्तमं वरं परियाहोपशमनं धम्मतेजेन सोत्तिनानस्सन्तु बद्धवा सभ्ये भयावोपगमिन्तु ते सक्त्वा संघरत्नं औषधम् उत्तमं वरं पाहुनेयं पाहुनेयं संघतेजेन सोत्तिनानस्सन्तु बद्धवा सभ्ये रोगावोपशमिन्तु ते यं किञ्चिरत्नं लोके विद्यते विविधा पुत्ररत्नं बुद्धसमं नास्ति यस्मादुत्ति भवन्तु ते यं किञ्चिरत्नं लोके विद्यते विविधा पुत्ररत्नं धम्मसमं नास्ति तस्मादुत्ति भवन्तु ते यं किञ्चिरत्नं लोके विद्यते विविधा पुत्ररत्नं संघसमं नास्ति
तस्मादुत्थि भवन्तु ते नद्धि मे शरणं अन्यं बुद्धो मे शरणं वरं एतेन सत्यवाक्येन होतु ते जयमङ्गलं नद्धि मे शरणं अन्यं धम्मो मे शरणं वरं एतेन सत्यवाक्येन होतु ते जयमङ्गलं नद्धि मे शरणं अन्यं सङ्घो मे शरणं वरं एतेन सत्यवाक्येन होतु ते जयमङ्गलं सब्बीतियो विवज्जन्तु सब्बरोगो विनश्यतु मा ते भवत्वन्तरायो सुखे दीर्घायुको भव सब्बीतियो विवज्जन्तु सब्बरोगो विनश्यतु मा ते भवत्वन्तरायो सुखे दीर्घायुको भव सब्बीतियो विवज्जन्तु सब्बरोगो विनश्यतु मा ते भवत्वन्तरायो सुखे दीर्घायुको भव भवतु सब्बमङ्गलं रक्षन्तु सब्बदेवता सब्बबुद्धानुभावेन सदा तुष्टि भवन्तु ते भवतु सब्बमङ्गलं रक्षन्तु सब्बदेवता सब्बधर्मानुभावेन सदा तुष्टि भवन्तु ते भवतु सब्बमङ्गलं रक्षन्तु सब्बदेवता सब्बगङ्गानुभावेन सदा तुष्टि भवन्तु ते अक्षतयक्षभूतानं पापग्रहनिवारणा परित्रासानुभावेन हन्तु ते समुपद्रवेण अक्षतयक्षभूतानं पापग्रहनिवारणा परित्रासानुभावेन हन्तु ते समुपद्रवेण अक्षतयक्षभूतानं पापग्रहनिवारणा परित्रासानुभावेन हन्तु ते समुपद्रवेण तावताजम्हे सम्भृतं पुण्यसम्पदं सब्बे देवा अनुमोदन्तु सब्बसम्पत्तिसिद्धिया दानं ददन्तु श्रद्धाय शीलं रक्षन्तु सर्वदा भावना विगता हन्तु गच्छन्तु देवतागता सब्बे बुद्धा बलपद्धा पच्चेकानं च यम्बलं हरहन्तानं च तेजेन रक्षं बन्धामि सब्बदो सब्बे बुद्धा बलपद्धा पच्चेकानं च यम्बलं हरहन्तानं च तेजेन रक्षं बन्धामि सब्बदो सब्बे बुद्धा बलपद्धा पच्चेकानं च यम्बलं हरहन्तानं च तेजेन रक्षं बन्धामि सब्बदो आकाशट्टा च भूमट्टा देवानागामैत्रिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु लोकशासनं आकाशट्टा च भूमट्टा देवानागामैत्रिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु लोकशासनं आकाशट्टा च भूमट्टा देवानागामैत्रिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु लोकशासनं देवो वස්සतु कालेन सत्सम्पत्तिहेतु च पीतो भवतु लोको च राजा भवतु धम्मिको